ॐ मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। ॐ ह्रौं क्ष्रौं ग्लौं हुं क्षौं। ॐ नमो भगवते पञ्चवक्त्र हनुमते प्रकटपराक्रमाक्रान्तसकलदिग्मण्डलाय निजकीर्तिस्फूर्तिधावल्यवितानायमान जगत्त्रितयाय अतुलबलैश्वर्यरुद्रावताराय मैरावणमदवारणगर्वनिर्वापनोत्कण्ठकण्ठीरवाय ब्रह्मास्त्रगर्वसर्वङ्कषाय वज्रशरीराय लङ्कालङ्कारहारिणे तृणीकृतार्णवलङ्घनाय अक्षशिक्षणविचक्षणाय दशग्रीवगर्वपर्वतोत्पाटनाय लक्ष्मणप्राणदायिने सीतामनोल्लासकराय राममानसचकोरामृतकराय मणिकुण्डलमण्डितगण्डस्थलाय मन्दहासोज्ज्वलन्मुखारविन्दाय मौञ्जीकौपीनविराजत्कटितटाय कनकयज्ञोपवीताय दूर्वारवारकीरितलम्बशिखाय तटित्कोटिसमुज्ज्वलपीताम्बरालङ्कृताय तप्तजाम्बूनदप्रभाभासुररम्यदिव्यमङ्गलविग्रहाय मणिमयग्रैवेयाङ्गदहारकिङ्किणी किरीटोदारमूर्तये रक्तपङ्केरुहाक्षाय त्रिपञ्चनयन स्फुरत्पञ्चवक्त्रखट्वाङ्ग त्रिशूलखड्गोग्रपाशाङ्कुशक्ष्माधरभूरः कौमोदकी कपाल हलभृद्दशभुजाटोपप्रतापभूषणाय वानरनृसिंहतार्क्ष्यवराह हयग्रीवाननधराय निरङ्कुशवाग्वैभवप्रदाय तत्त्वज्ञानदायिने सर्वोत्कृष्टफलप्रदाय सुकुमारब्रह्मचारिणे भरतप्राणसंरक्षणाय गम्भीरशब्दशालिने सर्वपापविनाशाय रामसुग्रीवसन्धानचातुर्यप्रभावाय सुग्रीवाह्लादकारिणे वालिविनाशकारणाय रुद्रतेजस्विने वायुनन्दनाय अञ्जनागर्भरत्नाकरामृतकराय निरन्तररामचन्द्रपादारविन्दमकरन्दमत्तमधुरकराय मानमानसाय निजवालवलैकृतकपिसैन्यप्राकाराय सकलजगन्मोदकोत्कृष्टकार्यनिर्वाहकाय केसरीनन्दनाय कपिकुञ्जराय भविष्यद्ब्रह्मणे। ॐ नमो भगवते पञ्चवक्त्र हनुमते तेजोराशे एह्येहि देवभयम् असुरभयम् गन्धर्वभयम् यक्षभयम् ब्रह्मराक्षसभयम् भूतभयम् प्रेतभयम् पिशाचभयम् विद्रावय विद्रावय राजभयम् चोरभयम् शत्रुभयम् सर्पभयम् वृश्चिकभयम् मृगभयम् पक्षिभयम् कृमिभयम् कीटकभयम् खादय खादय। ॐ नमो भगवते पञ्चवक्त्र हनुमते जगदाश्चर्यकरशौर्यशालिने एह्येहि श्रवणजभूतानां दृष्टिजभूतानां शाकिनी ढाकिनी कामिनी मोहिनीनां भेतालब्रह्मराक्षससकलकूष्माण्डानां विषयदुष्टानां विषमविशेषजनानां भयं हर हर मध मध भेदय भेदय छेदय छेदय मारय मारय शोषय शोषय प्रहारय प्रहारय ठा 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 खा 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 खे खे। ॐ नमो भगवते पञ्चवक्त्र हनुमते शृङ्खलाबन्धविमोचनाय उमामहेश्वर तेजो महिमावतार सर्वविषभेदन सर्वभयोत्पाटन सर्वज्वरछेदन सर्वभयभञ्जन। ॐ नमो भगवते पञ्चवक्त्र हनुमते कबलीकृतार्कमण्डलभूतमण्डलप्रेतमण्डलपिशाचमण्डलान् निर्घाटय निर्घाटय। भूतज्वर प्रेतज्वर पिशाचज्वर माहेश्वरज्वर भेतालज्वर ब्रह्मराक्षस ज्वर ऐहिकाहिकज्वर द्वियाहिकज्वर त्रियाहिकज्वर चातुर्धिकज्वर पाञ्चरात्रिकज्वर विषमज्वर दोषज्वर ब्रह्मराक्षसज्वर भेताल पाश महानागकुल विषं निर्विषं कुरु कुरु झट झट दह दह। ॐ नमो भगवते पञ्चवक्त्र हनुमते कालरुद्ररौद्रावतार सर्वग्रहानोच्छाटयोच्छाटया। आहा आहा एहि एहि दश दिशो बन्ध बन्ध सर्वतो रक्ष रक्ष सर्वशत्रून् कम्पय कम्पय मारय मारय दाहय दाहय कबलय कबलय सर्वजनान् आवेशय आवेशय मोहय मोहय आकर्षय आकर्षय। ॐ नमो भगवते पञ्चवक्त्र हनुमते जगद्गीतकीर्तये प्रत्यर्थिदर्पदलनाय परमन्त्रदर्पदलनाय परमन्त्रप्राणनाशाय आत्ममन्त्रपरिरक्षणाय परबलं खादय खादय क्षोभय क्षोभय हारय हारय त्वद्भक्तमनोरथानि पूरय पूरय। सकलसञ्जीविनी नायकवरं मे दापय दापय। ॐ नमो भगवते पञ्चवक्त्र हनुमते। ॐ ह्रौं क्षरौं क्ष्रियौं ग्लौं ह्सौं श्रीं ह्रीं घ्रीं ॐ ह्रूं क्लीं ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः हुं फट् खे खे हुं फट् स्वाहा। ॐ नमो भगवते वायुनन्दनाय। ॐ हरिमर्कटमर्कटाय स्वाहा। ॐ।